श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रियवतु। गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यातगिषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या तव तया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिजाकशीः। यामिषुं गिरिशं तहस्ते बिभर्त्यत्तवे शिवां गिरित्रतां कुरु माहि गुंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदघट्मगुं सुमना असत्। अध्यवोचदति वक्ता प्रथमो देव्योऽभिषक्। अहेगच्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यत्ताम्रो अरुण उत बभ्रुत्तु मङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु श्रितास्तकत्रशो वैशागं हेडगीमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुत हार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधोगे अत्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्जदन्ननत्वमुभयोरात्नियोर्ज्यां याश्च ते हस्तगिषवः भगवो वपा। अवतत्यधनुस्त्वगं सहस्राक्षशतेषु धे। निशीर्य शल्याणां मुखा शिवो न सुमना भव। विज्यं तनुकपर्दिनो विशल्यो बाणवागम् उत। अनेशन्नत्येष वहाभुरस्य निशं गतिः। या ते हेतिर्मीडुट्टमहत्ते बभूव ते धनुः। तयात्मान् विच्युतस्त्वमयट्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां। तव धन्वने परिते धन्वनो खेतिरस्मान् वृणक्तु विश्वतः। अधो जगिषुधिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतगे नमो नमो वृक्षेभ्यो हरिकेशेभ्य पशूनां पतगे नमो नमः सस्पिञ्चराग्यत्विषीमते पधीनां पतगे नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतगे नमो नमो हरिकेशायोपवीतिने पुष्टानां पतगे नमो नमो भवस्य हेत्यै जगतां पतगे नमो नमो रुद्रायातताविने क्षेत्राणां पतगे नमो नमः सूताय हन्त्याय वनानां पतगे नमो नमो रोहिताय स्तपतगे वृक्षाणां पतगे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतगे नमो नमो भुवन्तगे वारिवस्कृतायौषधीनां पतगे नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतगे नमो नमः कृष्णवीताय धावते सत्त्वनां पतगे नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतगे नमो नमः ककुभाय निषङ्गिणे सेनानां पतगे नमो नमो निषङ्गिणगिषुधिमते तस्कराणां पतगे नमो नमो वञ्चते परिवञ्चते स्थायूनां पतगे नमो नमो निचेरवे परिचरायारण्यानां पतगे नमो नमः सृकाविभ्यो जिगागुं सद्भ्यो मुट्नतां पतगे नमो नमो सीमद्भ्यो नक्तं चरद्भ्य प्रकृन्तानां पतगे नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतगे नमो नमगिषुमद्भ्यो तन्वाविभ्यश्च वो नमो नम आतन्वानेभ्य प्रदिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्य शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नम उगणाभ्य त्रिगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः। क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्य सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्य संग्रहेतृभ्यश्च वो नमो नमः तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्य कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः गिषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्य श्वनिभ्यश्च वो नमो नमः श्वभ्य श्वपदिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुट्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृकते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वद्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय चाशुरधाय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च कनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वट्याय च वट्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेत्म्याय च नमो वास्तव्याय च वास्तुपाय च। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो। अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आताद्याय च लाद्याय च नमः षट्प्याय च फेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः गिरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तगे च नमो गोष्ट्याय च गृह्याय च नमः स्थल्प्याय च गेक्याय च नमः काट्याय च गह्वरेष्टाय च नमो हृदयाय च निवेट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च विघ्नते च नमः खिदते च प्रखिदते च नमो वत्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः। द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत्। या ते रुद्रशिवा तनो शिवा विश्वाकभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे। इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम्। यथा नश्चमसद्विपदे चतुष्पदे विश्वं दुष्टं ग्रामे आत्मन्ननातुरम्। मृडानो रुद्रोतनो मयत्कृति क्षयद्वीराय नमसा विधेमते। यच्चं च योश्च मनुराग्यजे पिता तदस्यामतव रुद्रप्रणीतौ। मानो महान्तमुतमानो अर्भकं मान उक्चन्दमुतमान उक्षितम्। मानो वधीः पितरं मोत मातरं प्रियामान स्तनुवो रुद्ररीरिषः। मानस्तोके तनगे मान आयुषि मानो गोषु मानो अच्वेषु रीरिषः। वीरान्मानो रुद्रभामितो वधीर्हविष्मन्दो नमसा विधेमते। आरात्ते गोघ्नमुत पूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु। रक्षाजनो अधिजदेव ब्रूह्यदाचन शर्म यच्चद्विबरुहाः। सुहि श्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्रुमुग्रम्। मृडाजरिद्रे रुद्रस्तवानो अन्यन्ते आत्मन्निव बन्धु सेनाः। परिणो रुद्रस्य हेतर्वृणक् परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवद्भ्यस्तनुष्वमीड्वस्तोकायतनयाय मृडय मीडुष्टमशिवतमशिवो नत्सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसानमाचरपिनाकं बिभ्रतागहे विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमत्मन्निवपन्तु ताः सकस्राणि सकस्रदा बाहुवोत्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषागुं सकस्रयोजने वधन्वानि तन्मसे अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठा शर्वा अतः क्षमाचराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सत्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिपदो जनान् ये पथां पदिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः ययेतावन्तश्च भूयागुंधश्च दिशो रुद्रावितस्तिरे तेषागुं तकत्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिविगेषावन्नं वातो वरुषमिषव तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमस्तेनो मृडयन्तु तेय दिक्ष्मो यच्च नोद्वेष्टितं वोजं दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्तुय ओषधीषु यो रुद्रो विश्वा भुवना विवेच तस्मै रुद्राय नमो अस्तु। ये ते सहस्रमयुतं पाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टुहियस्तुषुस्तु धन्वायो विश्वत्यक्षयति भेषजस्य यक्ष्वा महेशो मनसाय रुद्रं नमोभिर्देवमसुरन्दुवस्य। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विच्यभेषजोयग शिवाभिमरुषणः। ॐ शान्ति शान्ति शान्तिः। अग्नाविष्णो सजोषसेमा वर्धन्तु वाङ्गिरः। ध्युम्नैर्वाचेभिरागतम् वाजच्च मे प्रसवच्च मे प्रयतिच्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरच्च मे श्लोकच्च मे श्रावच्च मे श्रुतिश्च मे ज्योतिश्च मे सुवच्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परूगुंषि च मे शरीराणि च मे जैट्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मच्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयच्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वत्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोच्च मे प्रसोच्च मे सीरं च मे लयच्च मरुतं च मे ऋतं च मे यक्ष्मं च मे नामयच्च मे जीवातुच्च मे दीर्घायुत्मं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊप् च मे सोनृता च मे पयच्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयच्च मे रागच्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाक् च मेऽन्नं च मे क्षुक् च मे व्रीकयच्च मे यवाच्च मे माषाच्च मे तिलाच्च मे मुद्गाच्च मे खल्वाच्च मे गोधूमाच्च मे मसुराच्च मे प्रियङ्गवश्च मेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे। अस्मा च मे मृत्तिका च मे गिरयच्च मे पर्वताच्च मे सिकताच्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च म अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्टपत्यं च मे कृष्टपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम्। वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च म अर्थश्च म गेमश्च म गितिश्च मे गतिश्च मे अग्निश्च मगिन्द्रश्च मे सोमश्च मगिन्द्रश्च मे सविता च मगिन्द्रश्च मे सरस्वती च मगिन्द्रश्च मे पूषा च मगिन्द्रश्च मे बृहस्पतिश्च मगिन्द्रश्च मे मित्रश्च मगिन्द्रश्च मे वरुणश्च मगिन्द्रश्च मे त्वष्टा च मगिन्द्रश्च मे धाता च मगिन्द्रश्च मे विष्णुश्च मगिन्द्रश्च मे शिनौ च मगिन्द्रश्च मे मरुतश्च मगिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मगिन्द्रश्च मेऽन्तरिक्षं च मगिन्द्रश्च मे द्यौश्च मगिन्द्रश्च मे दिशश्च मगिन्द्रश्च मे मूर्धा च मगिन्द्रश्च मे प्रजापतिश्च मगिन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतुग्रहाश्च मे ते ग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माघेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वात्नीवतश्च मे हार्यो जनश्च मे इत्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधपनीयश्च म आग्नेर्दं च मे हविर्दानं च मे गृहाश्च मे सदश्च मे प्रोडाशाश्च मे पचताश्च मे वभृतश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे चक्वरीरं कुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतं च मेहो रात्रयोर्वृष्ट्या बृहद्रदं तरे च मे। यज्ञेन कल्पेता। गर्भाच्च मे वत्साच्च मेत्ययविश्च मेत्ययवी च मे दित्यवाक्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाक्च मे तुर्यौही च मे पट्टवाक्च मे पट्टौही च म उक्षा च मे वशा च म ऋषभच्च मे देखच्च मे नड्वाङ् च मे धेनुच्च म आयुर्यज्ञेन कल्पताम्। प्राणो यज्ञेन कल्पताम्। अपानो यज्ञेन कल्पताम्। व्यानो यज्ञेन कल्पताम्। चक्षुर्यज्ञेन कल्पतागश्रोत्रं यज्ञेन कल्पताम्। मनो यज्ञेन कल्पताम्। वाग्यज्ञेन कल्पताम्। आत्मा यज्ञेन कल्पताम्। यज्ञो यज्ञेन कल्पताम्। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मगेकत्रिंशच्च मे त्रयत्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवच्चाभिजच्च क्रतुश्च सुवश्च मूर्धा च व्यत्नियस्यान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। इडादेवहोर्मनुर्यज्ञनी बृहस्पतिरुद्धामदानि शगुंशिष विश्वे देवासोक्तवाच पृथिवीमातिर्मामाहिगुंसेर्मधुमदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्या मनुष्येभ्यत्तं मा देवा अवन्तु शोभागे पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीरुषा पुरुषः सहस्राक्षत्सहस्रपात्। स भूमिं विच्यतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा। अतोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादत्यामृतं दिवि त्रिपादोर्ध्व उतैर्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत्। शासनानशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत। पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अत्यासीदाज्यम् ग्रीष्मगित्मच्छरद्धभिः सप्तात्यासन्परिधयः त्रिसप्तसमिदकृताः देवा यज्ञं तन्वानाः अपध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषयच्च ये तस्माद्यज्ञाः सर्वहुतः सम्भृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः रुचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुत्तस्मादजायत तस्मादच्वा अजायन्त ये केचो भयातदः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू काबूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रच्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागं अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यं। आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदात्ते। धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च दस्रः। तमेवं विद्वानमृतैक भवति नान्यपन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। तेहनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। अद्यत्सम्भूतपृथिव्यैरसाच्च विच्चकर्मणत्तमवर्तताधि। तस्य त्वष्टा विततद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्। तमेवं विद्वानमृतगिक भवति नान्यपन्था विद्यते अनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते। तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः। यो देवेभ्य आतपति यो देवानां पुरोहितः। पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये। रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्। यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे। ह्रीच्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण तच्छय्योरावृणीमहे। गातुं न्याय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अत्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति। शान्तिः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर। हरिः ॐ तत्सत्। श्री साईश्वरार्पणमस्तु। शान्ति शान्ति शान्तिः।